ॐ समिद्युवसे वृषन्नग्ने विश्वान्यर्य आ इळस्पदे समिध्यसे स नो वसून्याभर संगच्छध्वं संवदध्वं संभो मना आंसि जानताम् देवा भागं यथा पूर्वे संजानाना उपासते समानो मन्त्रः समितिः समानी समानं मनः सह चित्तमेषाम् समानं मन्त्रमभिमन्त्रयेव समानेन वो हविषा आजुहोमि समानीव आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा आवस्सु सहासति ॐ शान्तिः शान्तिः शान्तिः।